वानरस्य चातुर्यम्। एकस्मिन् नदी तटे जम्बुवृक्षः वर्तते, तस्मिन् कः अपि वानरः वसति। सः नित्यं मधुराणि जम्बूफलानि खादति। तस्यां नद्यां एकः मकरः अपि वसति, सः वानरस्य मित्रं विद्यते। वानरः मकराय अपि मधुराणि जम्बूफलानि यच्छति। क्वचित् मकरः अपि कपिं विहारार्थं पृष्ठे उपवेश्य नद्यां तरति स्म। एकदा मकरः स्वभार्यायै मधुराणि जम्बूफलानि अनयत्। मकरस्य जाया फलानि अखादत्। ततः सा अचिन्तयत्, यः प्रतिदिनम् ईदृशाणि मधुराणि फलानि भक्षयति तस्य हृदयं कीदृशं मधुरं भवेत्, अहं तत् केन प्रकारेण लभे इति। स मकरम् अवदत्, अहं तस्य कपेः हृदयम् इच्छामि। ततः मकरः नद्याः तटम् अगच्छत्। कपिः तस्मै फलानि अयच्छत्। तदनन्तरं कपिः मकरस्य पृष्ठे उपाविशत्, यथा पूर्वं तौ विहारार्थम् अगच्छता। कपिना सह स नद्याः जले अतरत्। नद्याः मध्ये स कपिम् अगदत्, मम पत्नी तव हृदयम् इच्छति। चतुरः प्लवङ्गं शीघ्रम् अभाषत, मम हृदयं तु अहं वृक्षे एव अमुञ्चम्। तदानीतुं मां पुनरपि नदीतटं नय। मूर्खः मकरः तथा आचरत्। तदा शाखामृगः सत्वरं वृक्षस्य विटपम् आरोहत् अभाषत च, मूर्खः अपि हृदयं शरीरात् पृथक् वर्तते। अद्यावयोः मैत्री समाप्तिम् अगच्छत्।